नमस्ते। ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदायकर्तृभ्यो वंशऋषिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। ॐ नमो भगवते वैवस्वताय मृत्यवे ब्रह्म विद्याचार्याय नचिकेतसे च। दशम मंत्र का उच्चारण क्रम। यदेवेह तदमुत्र यदेवेह तदमुत्र यदमुत्र तदन्विह यदमुत्र तदन्विह मृत्योः स मृत्युमाप्नोति मृत्योः मृत्युमाप्नोति य इह नानेव पश्यति य ह्यनानेव पश्यति। मन मनसैवेदमाप्तव्यम् नेह नानास्ति किंचन नास्ति किंचन मृत्योः स मृत्युं गच्छति मृत्योः स मृत्युं गच्छति य इह नानेव पश्यति य ह्यनानेव पश्यति। अंगुष्ठमात्रः पुरुषो अंगुष्ठमात्रः पुरुषो मध्य आत्मनि तिष्ठति तिष्ठति ईशानं भूतभव्यस्य न ततो विजुगुप्सते
न ततो विजुह्वते एतद्वै तत् एतद्वैतत् अङ्गुष्ठमात्रः पुरुषो अङ्गुष्ठमात्रपुरुषो ज्योतिरिवाधूमकः ज्योतिरिवाधूमकः ईशानो भूतभव्यस्य ईशानो भूतभव्यस्य स एवाद्य स उष्वः स एवाद्यसः एतद्वै तत् यथोदकं दुर्गे वृष्टम् यथोदकं दुर्गे वृष्टम् पर्वतेषु विधावति पर्वतेषु विधावति एवं धर्मान् पृथक् पश्यन् एवं धर्मान् पृथक् तानेवानुविधावति विधावति पुनः अपि भेददर्शनापवादं ब्रह्मणः आह। अर्थात ब्रह्मणः यत् भेददर्शनं क्रियते, अर्थात ब्रह्मणि यः भेदः पश्यते, इत्युक्ते ब्रह्मणि भेदः नास्ति, न आसीत्, न च भवितुम् अर्हति, एकमेवाद्वितीयं तत्सत् इति। अतः तदेव पुनः अग्रे उच्यते। तत्र किंचित विचारः अपेक्ष्यते। संगति रूपेण पश्यामः, किंचित विमृश्यताम्। एवं रूपः आत्मा, अर्थात प्रकरणे यथा आत्मनः वर्णनं कृतं तद्रूपः अयम् आत्मा कथं संसार भावम् आप्नोति इति प्रश्नः, इति संशयः भवति। अत्र अस्माभिः ज्ञातव्यम्, आत्मा सत्य संकल्पः अस्ति। आत्मा कीदृशः अस्ति? सत्य संकल्पः अस्ति। तस्मिन् अर्थात तस्मिन् आत्मनि यादृशः संकल्पः स्फुरति तादृश भाव संपन्नः भवति आत्मा। आत्मा इत्युक्ते देहेन्द्रिययुक्तः तादात्म्यापन्नः आत्मा। तादात्म्यापन्ने आत्मनि मूलस्वरूपतया आत्मा सत्य संकल्पः अस्ति। अतः आत्मनि यादृशः संकल्पः स्फुरति तादात्म्यापन्नः आत्मा इत्युक्ते तादात्म्यम् अधिकृत्य यदि पश्यामः तर्हि तादृश भाव संपन्नः भवति। यतो हि मूलभूततया आत्मा तु सत्य संकल्पः अस्ति। इत्युक्ते प्रश्नः भवतां भवेत्, तर्हि वयं यत् किमपि संकल्पयामः तत् किमर्थं सत्यं न भवति? यतो हि तत् सत्यं न भवति इति नास्ति। तदर्थमेव वयं कर्माणि कुर्मः, तत्कर्मानुसारं वयं फलं प्राप्नुमः। परन्तु अशुद्धेन सह यदा भवामः, मनसि अशुद्धता, बुद्धौ अशुद्धता, तदानीं सत्य संकल्पः आत्मा यद्यपि अस्ति, परन्तु अशुद्धतायाः, मनसः अशुद्धतायाः, अंतःकरणस्य अशुद्धतायाः कारणेन तत्र तावत् फलं न लभ्यते। इत्युक्ते यदि मनः शुद्धम् इत्युक्ते अंतःकरणं शुद्धं चेत् वयं यत् चिन्तयामः तद् भविष्यति, तद् भवति। अतः बहवः बहूनाम् आशीर्वादेन फलं लभ्यते।
बहवः एकवारं तथा वदन्ति तथास्तु इति तेन तत्फलं लभ्यते अतः आत्मा सत्य संकल्पः इति। आत्मा स्वयं संकल्प स्वरूपः नास्ति, अर्थात आत्मा स्वयं संकल्प स्वरूपः नास्ति, परं सर्वेपि संकल्पाः तस्मिन्नेव स्फुर्यन्ति इति स्मरणीयम्। इत्युक्ते संकल्पः एतद्यदस्ति तद् आत्मा आत्मनः स्वरूपं न, आत्मनः संकल्पः इति स्वरूपं न, परन्तु आत्मा सत्य संकल्प स्वरूपः अस्ति। इत्युक्ते आत्मनि तत् अस्ति स्वरूपतया, यत् यथा चिन्त्यते तथा भविष्यति। परन्तु संकल्पः इत्युक्ते संकल्प स्वरूपता तदात्मनि नास्ति। तत् कुतः इति तदस्माभिः ज्ञातव्यम्। एतावता अस्माभिः तदेव पठ्यते। इत्युक्ते सर्वेपि संकल्पाः तस्मिन् आत्मनि एव स्फुर्यन्ते। तात्पर्यं किम्? आत्मनि एव, आत्मनः स्थितौ एव मनसः बुद्धौ ये केऽपि संकल्पाः सन्ति। संकल्पः कस्य धर्मः? मनसः संकल्प विकल्पः इति। एवं एते ये धर्माः सन्ति ते तस्मिन् आत्मनि स्फुर्यन्ते। यतो हि मनः तु जडात्मकं वर्तते, तस्मिन् स्फुरणा कथं भवेत्? चेतनस्य आवश्यकता भवति। अतः इत्युक्ते दृष्टान्तेन सह अस्माभिः अवगन्तव्यं चेत् कामवृत्त्या सह कामी भवति। यदा कामवृत्तिः भवति, कामनाः भवन्ति, तदा अहं कामी। यदा लोभवृत्तिः अस्ति तदा लोभी। अयमेव आत्मा कामवृत्त्या सह कामी, क्रोधवृत्त्या सह क्रोधी, लोभवृत्त्या सह लोभी, शरीरेण सह वर्तते, तस्मात् शरीरी भवति। वस्तुतः सः इत्युक्ते अयम् आत्मा न कामी न च क्रोधी इति। यथा इदानीम् एतदेव अग्रिम मंत्रे दृष्टांत रूपेण यद् उच्यते, यथा धरायां पृथिव्याम् अथवा गिरिकन्दरासु गिरिशिखरेषु जलं भवति। वृष्टेः जलं, वर्षा यदा वर्षति तदा तत् जलं यत्र स्थानं लभ्यते तत्र प्रविशति। कदाचित् उपरि कश्चन सरोवरं प्राप्नोति, कदाचित् प्रपातमार्गेण अधः गच्छति, कदाचित् भूमौ समाप्तं भवति। अतः यत्र स्थानं लभ्यते तत्र प्रविशति। तत् नाम रूप युक्तं च भवति। यदि नचिकेत सरसि आगच्छति तर्हि नचिकेता सरः इति उच्यते। अत्र हिमालये अस्ति, समीपे एव अस्माकम् आश्रमतः किञ्चित् दूरे एव नचिकेता सरः अस्ति। केदारसरः अस्ति, केदारतालः, सहस्रतालः इत्यादि तालाः सन्ति, सराः सन्ति। तेषु सरांसि सन्ति, तेषु सर्वत्र एवं तत् जलं यत् गतं तर्हि तन्नाम रूपं प्राप्नोति। यदा गंगां प्रविशति गंगा रूपं गंगा नाम प्राप्नोति, यमुनां प्रविशति यमुना रूपं यमुना नाम प्राप्नोति, नर्मदां प्रविशति नर्मदा नाम नर्मदा रूपं प्राप्नोति। अर्थात यत्र पतितं चेत् तत्र नद्यादीनाम् एव नाम एवं रूपं तस्य जलस्य वस्तुतः नास्ति। तद् नाम यथा नर्मदा इति नद्याः नाम, नर्मदा जलं, नर्मदायां यत् जलम् अस्ति तद् वस्तुतः वृष्टौ पतितं वृष्टिद्वारा पतितं यत् जलं तत् तस्य तद् नाम रूपं तु न भवति। अतः इत्थमेव अयमात्मा अपि येन संकल्पेन युक्तः भवति तद् रूपः भवति, तद् रूपेण तिष्ठति इत्यर्थः।
एतमेव अर्थम् अत्र अग्रे वक्तुम् अयं मन्त्रः इत्युक्ते सामान्यतः एतानि उदाहरणानि जागतिकदृष्ट्या आसन्, परन्तु यदि मानवान् मनुष्यान् जीवान् इत्यादीन् स्वीकृत्य पश्यामः चेत् उदाहरणं यथा अयमेव आत्मा, कदाचित् देवता भवति खलु, इन्द्रादयः देवाः सन्ति। अयमेव आत्मा मनुष्यः अर्थात देव नर किन्नर इत्यादि सर्वरूपेण पशु पक्षी रूपेण अपि सर्वमेतत् वृत्तिकार्यमेव इति तात्पर्यम्। वृत्त्या सह प्रवाहे तिष्ठन् तद्रूपेण अभिव्यज्यते। परमात्मा यतो हि उपाधिमधिकृत्य एव परिचयं प्राप्नोति, अतः परमार्थतया इत्युक्ते परमार्थतया परमात्मनि न कोऽपि भेदः इति अयम् अंशः अग्रिमश्रुति द्वारा उच्यते। यथोदकं दुर्गे वृष्टं पर्वतेषु विधावति एवं धर्मान् पृथक् पश्यन् तानेव अनुविधावति इति। अत्र यथा दुर्गे वृष्टं उदकं पर्वतेषु विधावति एवं अर्थात तथा धर्मान् पृथक् पश्यन् तान् एव अनुविधावति इति अन्वयः। शब्दार्थः अस्ति यथा। यथा इत्युक्ते येन प्रकारेण इव दुर्गे, दुर्गे अर्थात दुर्गम देशे उन्नत प्रदेशे इत्यर्थः। वृष्टम, वृष्टम अर्थात सिक्तम वर्षारूपेण पतितम। उदकम, उदकम इत्युक्ते जलम। पर्वतेषु, पर्वतेषु अर्थात पर्वत उपत्यकासु, पर्वतोपत्यकासु तत्र विधावति, विधावति इत्युक्ते विविधेन धावति इति विधावति अर्थात पृथक् भूय प्रवहति, भिन्न भिन्न रूपेण कदाचित् वामतः दक्षिणतः जलं गच्छति। एवं, एवं अर्थात इत्थम, एवं प्रकारेण धर्मान्, धर्मान् अर्थात पृथक् पृथक् रूपान् नानोपाधीन् पश्यन् अवलोकयन् तान् एव अर्थात उपाध्यनुगुणान् एव अनुधावति तत्तत् भावमापद्यते इति भावः। इदानीं भाष्यं पश्यामः अर्थम्। सामान्यः अर्थः कः? यथा पर्वतेषु गिरिकन्दरासु वर्षायां यत् जलं सिक्तं भवति इत्युक्ते वृष्टं भवति, तत् जलं सर्वत्र इतस्ततः गच्छति, इतस्ततः गच्छति। तदानीं तत्तत् यत् ते ते धर्माः सन्ति इत्युक्ते सरोवरं प्राप्य सरोवरः भवति, कासारं प्राप्य कासारः भवति, भूमिं प्राप्य तत्र संलग्नः भवति, पुनः समा इत्युक्ते अन्ततो गत्वा समाप्तं भवति इति तात्पर्यं। तत्र तत्र गत्वा तस्य समाप्तिः। यदा एवमेव एवं धर्मान् पृथक् पश्यन् इत्युक्ते भिन्न भिन्न धर्मान् भिन्न भिन्न शरीराणि इति उपाधि दृष्ट्या भिन्न भिन्न रूपेण सर्वं पश्यन् तस्य एवं एव सः समाप्तः भवति, तन्नाम संसारे एव तस्य गतिः इति तात्पर्यम्। एतदेव बोधयितुम् अत्र इदानीं भाष्यं पश्यामः। यथोदकं यथोदकं दुर्गे दुर्गमे देशे दुर्गे दुर्गमे देशे उच्छ्रिते उच्यते पृष्टं सिक्तं पृष्ठं सिक्तं पर्वतेषु पर्ववत्सु पर्वतेषु पर्वतत्सु निम्नप्रदेशेषु निम्नप्रदेशेषु विधावति विकीर्णं सत् विनश्यति
विधावती नश्यति नश्यति एवं धर्मान् आत्मनः भिन्नान् भिन्नान् पृथक् पश्यन् पृथगेव प्रतिशरीरं पश्यन् पृथक् पश्यन् पृथगेव प्रतिशरीरं पश्यन् तान् एव शरीरभेदानुवर्तिनः तानेव शरीरभेदानुवर्तिनः अनुविधावति अनुविधायति शरीरभेदमेव शरीरभेदमेव पृथक् पुनः पुनः प्रतिपद्यते इत्यर्थः। पुनः प्रतिपद्यते यथा उदकम् यथा येन प्रकारेण जलम दुर्गे दुर्गे अर्थात दुर्गमे देशे दुस्तरेण गम्यते इति दुर्गमः यत्र गमनं बहु कठिनतया भवति काठिन्येन भवति तदुच्यते दुर्गमः। इत्युक्ते पर्वतशिखरादिकं हिमालये बहवः आगत्य ट्रेकिंग कुर्वन्ति, बहवः गन्तुं न शक्नुवन्ति, बहवः आगच्छन्ति केवलं 6 किलोमीटर एव पादाभ्यां गन्तव्यमस्ति यमुनोत्री, परन्तु गन्तुं न शक्नुवन्ति। अतः केचन अश्वं स्वीकुर्वन्ति, केचन डोली स्वीकुर्वन्ति, केचन मनुष्याः स्कन्धे स्थापयित्वा काञ्चन नयन्ति तान् स्वीकुर्वन्ति। सन्ति ते गन्तुं शक्नुवन्ति, बहवः मार्गे एव अहं गन्तुं न शक्नोमि इति उक्त्वा तिष्ठन्ति अथवा अन्यत् किमपि वाहनं स्वीकुर्वन्ति। इत्युक्ते तत्र गमनं बहु कष्टाय भवति, तादृशं क्षेत्रं दुर्गमक्षेत्रम् इति उच्यते। अतः तादृशदुर्गमे देशे पृष्ठम् इत्युक्ते उच्यते इत्युक्ते बहु उपरि स्थिते तादृशे वृष्टम इत्युक्ते सिक्तम अर्थात वर्षा काले यदा जलम वर्षति तत् वृष्टम जलम पतितम जलम पर्वतेषु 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 अर्थात पर्वत शिखरेषु अथवा भिन्न भिन्न पर्वतानां भिन्न भिन्न नामानि सन्ति। यथा हिमालय श्रेणी अस्ति तथैव मलयाग्र श्रेणी अस्ति, अथवा राजस्थाने पर्वतमाला अस्ति तस्य भिन्नं, भारतस्य दक्षिणदेशे पर्वतमाला तस्य भिन्नं नाम, एवं भिन्न भिन्नाः पर्वतमालाः सन्ति। तेषु सर्वेषु पर्वतेषु इत्युक्ते न केवलं पर्वतेषु अधः उपरि सर्वत्र इति अस्माभिः ज्ञातव्यं, परन्तु तत्र जलं यत् विधावति तदस्माकं कृते स्पष्टमस्ति। पर्वततः जलं पतति तज्जलम् अधः इत्युक्ते इयमेव गंगा गंगोत्रीतः उद्गमस्थानतः आरभ्य गंगासागरपर्यन्तं गच्छति। अतः एवं उपरिष्टात् अधः इति कथनस्य तात्पर्यं। पर्वतेषु पर्वतेषु इत्युक्ते पर्वतशिखरेषु इत्युक्ते भगवान् भाष्यकारः वदति पर्ववत्सु। पर्ववत्सु इत्युक्ते पर्वतः अस्ति, अनन्तरं ततः अधः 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 मध्ये मध्ये पर्वतस्य भागाः केचन तथा दृश्यन्ते, पर्वः इति उच्यते। यथा अत्र पर्वः इति उच्यते तद्वत् पर्वः इत्युक्ते केदारेषु गिरिकेदारेषु पर्वतकेदारेषु जलं पतितं पुनः गतं पतति अग्रे सरति गच्छति इति पर्वतवत्सु। पर्वतवत्सु तस्य तात्पर्यं किं भवति? उपरिष्टात् अधः पर्यन्तं मरुप्रदेशादिषु इत्यर्थः।
एवं सर्वत्र तज्जलं यत् पतति विधावति। विधावति इत्युक्ते विकीर्णं सत् इत्युक्ते पतितं जलं पुनः पृथक् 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 सम्भूय समाप्तं भवति। जल तद भूम्यां पृथिव्याम् अतः विकीर्णं सत् विनश्यति। एवं धर्मान् आत्मनः भिन्नान् इत्युक्ते एवमेव इदानीं किमस्ति उपाधयः सन्ति। उपाधिम् अतिकृत्य यदा पश्यति तदा अहं स्त्री अहं पुरुषः इत्यादि रूपेण चिन्तयति, भिन्न भिन्न रूपेण चिन्तयति। एवं भिन्न भिन्न रूपेण पृथक् पृथक् रूपेण यदा पश्यति तदा पृथक् एव प्रतिशरीरं पश्यन् इत्यर्थः। किं भवति? तान् एव शरीरभेदानुवर्तिनः अनुविधावति इत्युक्ते एवं यदा पश्यति तदा तत्तत् भेदानुसारेण अनुसारेण शरीर भेदानुसारेण एव तत्रैव तादात्म्यं प्राप्य तदनुसारमेव अनुविधावति। अनुविधावति इत्युक्ते एक शरीरानन्तरम् अपरं शरीरम्, एक शरीरानन्तरम् अपरं शरीरम्, मनुष्य शरीरानन्तरं पशु शरीरम्। एवं कदाचित् ऊर्ध्वक्रमेण कदाचित् अधोक्रमेण कदाचित् देवपर्यन्तं सर्वलोकपर्यन्तं गच्छति, कदाचित् नरके सर्वत्र वासं करोति, भिन्न भिन्न शरीरान् प्राप्नोति। तदेव वक्तुमत्र उच्यते शरीर भेदमेव पृथक् पुनः पुनः पृथक् पृथक् अर्थात भिन्न भिन्न शरीर भेदं पुनः पुनः प्रतिपद्यते इत्यर्थः। वारं वारं शरीर भेदमेव प्राप्नोति। तो तानेव अनुविधावति इत्युक्ते इदानीं किञ्चित् सरल शब्दद्वारा अवगच्छामः। निर्धर्मकम् आत्मानम् एव प्रतिशरीरं नानाविधान् धर्मान् पश्यन् मनुष्यः। वयं कथं पश्यामः? वस्तुतः आत्मा अशरीरी परन्तु शरीरी इति पश्यामः खलु। आत्मा पुरुषः नास्ति परन्तु पुरुषः इति पश्यामः खलु। आत्मा स्त्री नास्ति परन्तु स्त्री इति पश्यामः खलु। अतः यस्मिन् धर्माः न सन्ति सः निर्धर्मकः अस्ति। आत्मा निर्धर्मकम् अस्ति, सर्वधर्म विरहितम्। एवं निर्धर्मक शरीरं वयं भिन्न भिन्न रूपेण नानाविधान् धर्मान् पश्यन् इत्युक्ते पश्यन्तः वयम् अथवा पश्यन् मनुष्यः स्वस्वभाव विपरीतं संसारभावं प्राप्नोति। आत्मनः स्वभावे संसारगतिः नास्ति। आत्मा तु न जन्म प्राप्नोति न च तस्य मरणं, परन्तु अहं जन्मोत्सवमपि आचरामि, अनन्तरं मम मृत्युतिथि अपि चित्रे लिखितं भविष्यति। गृहं गच्छामः चेत् गृहे एकं चित्रं भवति, मम माता मम पिता अमुक दिनाङ्के जन्म अमुक समये मरणम् इति तत्र प्राप्यते। अतः एवं भिन्न भिन्न संसार भावं प्राप्नोति। अनात्मना सह तादात्म्यमेव संसार भावस्य प्राप्तिः। अनात्मना सह तादात्म्यम् एव संसार भावस्य प्राप्तिः अस्ति। अतः ज्ञानेन तादात्म्यं यदा गच्छति तदा संसारः गच्छति इति। वस्तुतः आत्मनि संसार स्पर्शोऽपि नास्ति, परं तादात्म्येन संसारी भवति। गुणेन सह तादात्म्यं तदा गुणी इव दृश्यते आत्मा। दोषेण सह तादात्म्यं चेत् दोषवान् इति दृश्यते। कुत्र अयं चेतनः कुत्र च जडधर्माः इत्युक्ते देहादयः जडधर्माः सन्ति। कुत्र आत्मा चेतनः, परन्तु अयमेव चेतनः आत्मा
यद्यपि आत्मा कदापि देहः भवितुं न अर्हति, परन्तु बहु खेदस्य विषयः अस्ति। अन्त दुःखेन वदामः, तादात्म्येन अहं पुरुषः, अहं स्त्री इति व्यवहारं कुर्मः इति अवगच्छामः। अतः एतदेव मूलं कारणमस्ति संसारे भवितुम् इति एतेन मन्त्रेण निर्दिष्टम्। इदानीम् अग्रिममन्त्रस्य किञ्चित् सङ्गतिं पश्यामः। एवं ये भेदद्रष्टारः सन्ति तेषां भेददृष्टीनां का गतिः भवति इत्युक्ते एवं प्रकारेण आत्मानं भिन्न भिन्न उपाधि दृष्ट्या विविधोपाधि दृष्ट्या ये आत्मानं पश्यन्ति ते सर्वे भेदद्रष्टारः। एतेषां भेददृष्टीनां का गतिः भवति इति निर्दिष्टं। निर्दिश्य इदानीं समाप्त भेदः नाम इत्युक्ते ये पुनः एकम् अद्वयं विशुद्धम् आत्मानं चैतन्यघनम् आत्मानमेव पश्यन्ति तेषां विदुषां मुनीनां मननशीलानाम् आत्मा किं स्वरूपः भवति इति श्रुतिः अग्रिममन्त्र द्वारा निर्दिश्यते। अग्रिममन्त्रम् उच्चारयामः। तस्मात् पूर्वं किञ्चित् सङ्गतिः अस्ति। सङ्गतिं पश्यामः भाष्यं। यस्य पुनः विद्यावतः यस्य पुनः विद्यावतः विध्वस्तोपाधिकृत भेददर्शनस्य भेददर्शनः दर्शनस्य विशुद्ध विज्ञान घनैकरस ज्ञानधनैकरस विशुद्ध विज्ञान रसम अद्वयम् आत्मानं पश्यतः विजानतः मुनेः मननशीलस्य आत्मस्वरूपं कथं भवति यस्य पुनः इत्युक्ते यः पुनः विद्वान् अस्ति आत्मवित् अस्ति तदर्थम उच्यते विद्यावतः अर्थात विद्यावान। यह विद्यावान अस्ति विद्वान अस्ति। विद्यावान इत्युक्ते बहवः सन्ति आत्मानं विद्वान् इति वदन्ति खलु। बहूनां तु अवटङ्कः सर्नेमपि विद्वान् भवति। विद्वान् अमुकः इति लिखन्ति खलु विद्वान्। अथवा ये केपि पठितवन्तः सन्ति, प्रायः सर्वे पठितवन्तः सन्ति, परन्तु तेषु केचन ये साइंटिस्ट इत्यादयः सन्ति अथवा वैद्याः सन्ति, तादृशाः व्यवसाये किञ्चित् विशिष्टं पठितवन्तः तेपि आत्मानं किं विद्वान् एव इति वदन्ति। विद्वान् इत्युक्ते एजुकेटेड, सर्वः अपि विद्वान् एव। भगवान् भाष्यकारः वदति तादृशः विद्वान् अत्र न। कीदृशः विद्वान्? विध्वस्तोपाधिकृत भेद दर्शनः। यस्य उपाधिकृत भेद दर्शनम यदस्ति तद विध्वस्तम इत्युक्ते नष्टम। उपाधिकृत भेद दर्शनम इत्युक्ते उपाधिम अधिकृत्य स्त्री पुरुषः मनुष्यः देवः पशुः पक्षी इति उपाधिकृत भेदः अस्ति। उपाधिकृत अथवा इंद्रियादिकम् अधिकृत्य अपि उपाधिकृत भेदः भवति। अहं बुद्धिमान्, अहं मंदबुद्धिः, अहं तेजस्वी अथवा अहं मूर्खः
अहम बधिरः अहम काणः इति इन्द्रियादिकं मनः बुद्धि इत्यादिकं सर्वं स्वीकृत्य तस्य उपाधिकृत भेदः एव। एवं उपाधिभेदाः यस्य विध्वस्ताः सन्ति इत्युक्ते सर्व आत्मनि न कोऽपि भेदः इति तात्पर्यं। तादृशस्य इत्युक्ते यः विशुद्ध विज्ञान घनैक रसम अद्वयम् आत्मानं पश्यति तस्य, पश्यतः इत्युक्ते पश्यति तस्य, कथं पश्यति आत्मानं, विशुद्धम आत्मा पश्यति। विज्ञान घनैक रसम, विज्ञान घनैक रसम इत्युक्ते ज्ञान स्वरूपम, एक रस एक रसम एकात्म्यम एकमेव अद्वयम आत्मानं यः पश्यति तस्य पश्यतः विजानतः मुनेः। मुनेः मुनिः इत्युक्ते मननशीलत्वात् मुनिः मननशीलस्य। एवं यः यस्य स्वभावः एवमेव, शीलम् इत्युक्ते स्वभावः एवमेव जातः अस्ति, किमपि पश्यति चेत् सर्वत्र परमात्मानम् इत्युक्ते आत्मा एव उपाधि द्वारा एवं दृश्यते, उपाधि कारणेन एवं दृश्यते। अतः भगवद्गीतायाम् उच्यते शुनि चैव स्वपाके च पंडितः समदर्शिनः, तस्मादेव उक्तम्। एवं एतादृशस्य मुनेः आत्मस्वरूपं कथं भवति इत्युक्ते स्वस्मिन् तु पश्यति अन्यत्रपि तथैव कथं पश्यति इति तस्य कीदृशं स्वरूपम् इति अग्रिम मंत्र द्वारा उच्यते। मंत्रम् उच्चारयामः। यथोदकं शुद्धे शुद्धम् यथोदकं शुद्धे शुद्धम् आसिक्तं तादृगेव भवति, आसिक्तं तादृगेव भवति। एवं मुनेर्विजानतः, एवं मुनेर्विजानतः आत्मा भवति गौतम, आत्मा यथोदकं शुद्धे शुद्धम् आसिक्तं तादृगेव भवति एवं मुनिर्विजानतः आत्मा भवति गौतमः। यथा उदकम शुद्धे शुद्धम आसिक्तम तादृक् एव भवति, एवं मुनेः विजानतः आत्मा भवति गौतम इति पदच्छेदः। यथा उदकम शुद्धे आसिक्तम शुद्धम तादृक् एव भवति। एवं हे गौतम, हे गौतम इति वयम् आदौ अपि स्वीकर्तुं शक्नुमः, इदानीमपि स्वीकर्तुं। हे गौतम ततः आरभ्य हे गौतम यथा उदकं शुद्धे आसिक्तं शुद्धं भवति तादृक् एव भवति। एवं विजानतः मुनेः आत्मा भवति इति अन्वयः। शब्दार्थः किंचित एकैकस्य शब्दस्य कः अर्थः इति पश्यामः। यथा, यथा इत्युक्ते इव, केचन परिचिताः शब्दाः सन्ति एव। शुद्धे, शुद्धे इत्युक्ते प्रसन्ने। किमर्थं प्रसन्ने उच्यते इति वयं व्याख्यानसमये अर्थं विचारयामः। प्रसन्ने। आसिक्तम्, आसिक्तम् इत्युक्ते पृष्टम् इत्युक्ते वर्षायां पतितमिति। उदकम्, उदकम् इत्युक्ते जलम्। तादृक् एव, तादृक् एव अर्थात यथा अस्ति तथा, यथा रूपम् इत्युक्ते शुद्धं जलमस्ति अतः शुद्धमेव इति तात्पर्यं। तथैव शुद्धमिति भवति, भवति इत्युक्ते तिष्ठति। एवम् इत्थम् एव हे गौतम, हे नचिकेतः, नचिकेतसः कृते संबोधनमस्ति गौतमः। गौतमः इत्युक्ते
गौतम पदस्य अर्थत्वम् एकं तु गौतमः इति गौतम वंशे जातः इति गौतम ऋषेः वंशे अर्थात गौतम गौतमस्य अपत्यं पुमान् इति गौतमः इति एकं तस्मिन् वंशे जातः गौतम ऋषेः वंशे जातः इति गौतमः अथवा गौतम इत्युक्ते शुद्ध सत्वः वर्तते एव अतः शुद्ध सत्वः इति अर्थः भवति। हे गौतम अत्र यमराजः नचिकेतसं एवं विशेषणेन सन्मानयति। कीदृशः भवान् इत्युक्ते तादृश ऋषेः वंशे जातः भवान् इति एकम् अथवा शुद्ध सत्वः भवान् अवगन्तुं शक्नोति। भवान् अधिकारी अस्ति आत्मज्ञानस्य अतः भवते अहम् आत्मज्ञानं यच्छन् अस्मि एतादृशः भवान् हे गौतम इति। हे गौतम विजानतः मुनेः इत्युक्ते आत्मविदः इति मननशीलः। आत्मा आत्मा भवति इत्युक्ते भवति इति। भाष्यं पश्यामः। यथा उदकं यथा शुद्धे प्रसन्ने सिद्धे प्रसन्ने शुद्धं प्रसन्नं प्रसन्नं आसिक्तं प्रक्षिप्तं एकरसम् एव न अन्यथा तादृक् एव भवति आत्मा तादृक् एव भवति आत्मा अपि आत्मा अपि एवं एव भवति एकत्वं विजानतः मुनेः मननस्य हे गौतम तस्मात् उतार्तिक भेद दृष्टिम नास्तिक कुदृष्टिं च उज्झित्वा मातृपितृसहस्रेभ्यः अपि हितैषिणा वेदेन वेदेन तम आत्मैकत्व दर्शनम दर्शनम शान्तदर्पैः आदरणीयम् इत्यर्थः। इदानीं यः मुनिः मननशीलः अस्ति विद्वान् आत्मविद् सः कथं पश्यति यथा उदकम् इत्युक्ते पूर्वं यथा दृष्टान्तम् आसीत् तथैव दृष्टान्तम् अस्ति। अत्रापि वयम् अवगच्छामः वर्षायाः जलं यत् भवति तत् कीदृशं भवति क्षारं भवति वा? सुभाषितेषु उच्यते मेघाः समुद्रतः क्षारं जलं स्वीकृत्य मधुरं जलं यच्छन्ति उच्यते खलु। इत्युक्ते वृष्टेः जलं यदस्ति तत् तादृक् शुद्धं जलम् अस्ति। यदि साक्षात् कस्मिंश्चित् तादृशपात्रे स्वीकृतं चेत् तत् जलं 100% प्योर भवति, अति शुद्धम्।
तदेव जलम यदा वृक्षेषु पतति तदा वृक्षाः ततः पावर प्राप्नुवन्ति, शक्तिं प्राप्नुवन्ति। भूमितः लभ्यते सा शक्तिः पृथक्, जलतः लभ्यते सा शक्तिः अद्वितीया भवति। तादृशं परिशुद्धं जलमस्ति। अतः तदेव परिशुद्धं जलम परिशुद्धम आत्मा इव मलिन प्रदेशे प्राप्य मलिनं भवति खलु, शुद्ध प्रदेशे प्राप्य शुद्धमेव स्थास्यति। अतः तदेव जलम यदि शुद्ध जले पतति तर्हि शुद्धं भवति। मलिन जले यदि जलमपि मलिनम् अस्ति तत्र पतति चेत् तदपि मलिनं। यथा नद्यः भवन्ति तथैव नालाः अपि भवन्ति खलु, नलिकाः अपि भवन्ति। नदी नाला इति उच्यते, नाला इत्युक्ते नलिकाः। एवं नलिकाः भवन्ति, प्रणाल्यः भवन्ति, नालाः भवन्ति, तत्र अपि पतति। तत्र पतति चेत् तथा भविष्यति। अतः इदानीं यः विद्वान् अस्ति तस्य कृते कीदृशी दृष्टिः अस्ति? यथा शुद्धे, शुद्धे इत्युक्ते प्रसन्ने, प्रसन्ने इत्युक्ते शुद्धे वा प्रसन्नम् इति किमर्थं क्रियते? वस्तुतः अस्माभिः यदा प्रसन्नता प्राप्यते तदा अस्माकं का स्थितिः भवति? मनसि मालिन्यं न भवति, कपटं न भवति, छलं न भवति, तदा एव प्रसन्नता प्राप्यते। अर्थात मुक्ततया तदा वयं हास्यं कर्तुं शक्नुमः। प्रसन्नतायाः अर्थः कः? शुद्धता, शुद्धम्। अतः शुद्धे इत्युक्ते प्रसन्ने, प्रसन्ने, प्रसन्ने जले, शुद्धे जले तत्पतितं जलम कीदृशं स्थास्यति? शुद्धम् एव। अतः अत्र उच्यते आसिक्तं प्रक्षिप्तं तत् जलम शुद्धं प्रसन्नमेव। प्रसन्ने प्रसन्नम, शुद्धे जले पतितं जलम शुद्धं, प्रक्षिप्तं जलम शुद्धं। शुद्धम् इत्युक्ते एकरसमेव। अर्थात पतितं यत् जलं तस्मिन् यस्मिन् पतति तच्च द्वयं समानमेव अस्ति। अतः एकरसं भवति। यदि क्षारे जले पतति तर्हि क्षारं भविष्यति, मधुरे जले पतिष्यति तर्हि मधुरं भविष्यति, आम्ले जले पतति चेत् आम्लं भविष्यति। परन्तु तदपेक्षया पृथक्। यदि न क्षारं न आम्लं न मधुरं न कटु न कषायं तादृशं जलं चेत् तद् रसमेव। इत्युक्ते द्वयोः ऐक्यम्, एकरसता एव भविष्यति। एवम् एकरसमेव, न अन्यथा। न अन्यथा इत्युक्ते अन्य प्रकारेण न भविष्यति। यथा पूर्वमन्त्रे दृष्टं तादृगेव भवति, तादृशमेव भवति। आत्मा अपि एवमेव भवति। यथा जलं तथैव आत्मा अपि। आत्मा स्वभावतः कथमस्ति? शुद्धः, परिशुद्धः। अतः आत्मा अपि एकत्वम्, आत्मनः एकत्वं विजानतः। इत्युक्ते उपाधिषु यः अनुभूयमानः अयम् आत्मा उपाधि दृष्ट्या एव पृथक् इति उच्यते। वस्तुतः आत्मा तो एकः एव अस्ति। उपाधि दृष्ट्या पृथक् पृथक् इति अस्ति, वस्तुतया तदेकमेव अस्ति। यदि अयम् अंशमपि स्वीकुर्मः, ईश्वर अंश जीव अविनाशी इति यथा तुलसीदासेन उच्यते। इत्युक्ते अहमेव अथा ममैवांशो जीवलोके जीवभूतः सनातनः इति यदा भगवान्
श्री कृष्णः भगवद्गीतायां वदति मम एव अंशः इत्युक्ते अंशरूपेण स्वीकुर्मः चेत् यस्मात् अयम् अंशः सः परिशुद्धः अर्थात् परिशुद्धः अंशः परिशुद्धमेव भवति यदा परिशुद्धः अहम् यदि मम अंतःकरणं परिशुद्धमस्ति तर्हि सत्यसंकल्पः अहं भविष्यामि यदि मम अंतःकरणः परिशुद्धं नास्ति अंतःकरणं परिशुद्धं नास्ति अहं सत्यसंकल्पः भवितुं नार्हामि अतः मालिन्यम् अंतःकरणे अंतःकरणस्य एव अंतःकरणं स्वयं जडरूपं तत् स्वयमपि मलिनमेव जडत्वात् परन्तु तदपि शुद्धं यतोहि शुद्ध सात्विक कार्यमस्ति सत्वगुण कार्यमस्ति परन्तु तदपि एवं सर्वमपि अनात्मानं दूरे प्रक्षिप्य यः पश्यति सः एव विजानाति तस्य विजानतः मुनेः मननशीलस्य अर्थात एवं यः मननशीलः मुनिः अस्ति हे गौतम हे नचिकेतः तस्मात् कुतार्किक भेद दृष्टिम नास्तिक कुदृष्टिम च चकार अस्ति अर्थात ये वृथा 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 तर्कान् उत्पादयन्ति किमपि किमपि उक्त्वा कथंचित् अपि वदन्ति आग्रहपूर्वकं भेदं पश्यन्ति अन्ततो गत्वा अहं मोक्षं नैच्छामि अहं तु भगवतः चरणम् इच्छामि बहुशुद्ध कल्पना अस्ति उत्तम कल्पना अस्ति उत्तमा भक्ति अस्ति परन्तु तत्रापि परमात्मनि भेददृष्टिः एव अस्ति तत्रापि भेदः एव पश्यते भगवतः चरणेषु भवामः इति सत्यं परन्तु भगवान् च इत्युक्ते परमात्मा च जीवात्मा च उभयस्य भेदः इति यः दृष्टः अस्ति तद् हानिकरम् अस्ति तदेकमेव अतः वृथा कुतर्कः न करणीयः तर्केण मतिरापनेया अर्थात तर्क बुद्धि द्वारा न एषा आपनेया एषा प्राप्तव्या न भवति एषा इत्युक्ते चितिः एतत् चैतन्यं न प्राप्यते एष आत्मा प्राप्तुं न शक्यते एषा बुद्धि न प्राप्यते इति एवमेव न बहुना तर्केण न बहुभाषणेन अपि प्राप्यते बहुतर्कद्वारा बहुभाषणेन अपि न प्राप्यते इति सर्वत्र उच्यते खलु अतः तार्किक भेद दृष्टि त्यक्तव्या एव तार्किक भेद दृष्टि त्यक्तव्या पुनः नास्तिक कुदृष्टिमपि कदाचित् तार्किक भेद दृष्टिमिति वदामः अतः अत्र शास्त्रेषु भिन्न भिन्न शास्त्राणि सन्ति खलु आस्तिक शास्त्राणि सन्ति नास्तिक शास्त्राणि अपि सन्ति आस्तिक शास्त्राणि इत्युक्ते वेद संबद्ध शास्त्राणि वेदेषु आस्था वर्तते सः नास्तिकः इति उच्यते वेदाः न प्रमाणं वेदेषु आस्था नास्ति येषां ते नास्तिकाः इति उच्यन्ते तेषामपि शास्त्राणि सन्ति अतः नास्तिक शास्त्र दृष्ट्या नास्तिक शास्त्रेषु भिन्न भिन्न तर्काः उत्पाद्यन्ते भिन्न भिन्न दृष्टिः तत्र स्थापिता भवति सा दृष्टिः अपि कुदृष्टिः एव न तु योग्य दृष्टिः अतः नास्तिक कुदृष्टिं च उज्जित्वा उभयमपि त्यक्त्वा मातृपितृसहस्रेभ्यः अपि हितैषिणा वेदेन उपदिष्टम् अर्थात वेदाः यत् उपदिशन्ति अत्र वेदानां कः स्वार्थः अस्माकं कृते वयं वेदेभ्यः किं दद्मः भवन्तः गुरुदक्षिणां यच्छन्ति चेत् अक्षयानन्दाय यच्छन्ति वेदेभ्यः यच्छन्ति वा उपनिषद्भ्यः यच्छन्ति वा ते अस्मान् उपदिशन्ति वेदाः
उपनिषदादयः यदुपदिशन्ति ते केवलं सर्वमानवानां कल्याणाय। माता अपि कदाचित् स्वार्थं कल्पयति। मम पुत्रः अस्ति, वृद्धावस्थायां सहायकः अस्ति, मम हस्त हस्तपादाः सन्ति एते इति, मम हस्तः अस्ति, मम चरणः एषः एव इति माता अपि चिन्तयति। एका माता कल्याणं चिन्तयितुं शक्नोति। काचित् मर्यादा भवेत्। दशमातरः, भगवान् भाष्यकारः वदति मातृपितृसहस्रेभ्यः अपि, अर्थात सहस्राधिकाः मातरः पितरः अपि मिलित्वा यावत् कल्याणं चिन्तयितुं न शक्नुवन्ति ततोपि अधिकम् हितैषी अस्ति वेदः। एवं एतेन हितैषिणा वेदेन उपदिष्टम् आत्मैकत्व दर्शनम्। हे गौतम, हे नचिकेतः, अथवा भवतां कृते वदामि चेत् भवन्तः सर्वे कृपया सावधानेन पश्यन्तु, शान्तदर्पैः आदरं कुर्वन्तु इति। शान्तदर्पैः आदरणीयम् इति वेदोपदेशः आदरणीयः इति तात्पर्यम्। शान्तदर्पैः इत्युक्ते अहङ्कारः अस्ति, वृथा अहङ्कारं सर्वं त्यक्त्वा शान्ततया शान्तमनसि सम्यक् चिन्तनं कृत्वा यदुच्यते तस्य विचारं कृत्वा वेदाः यत् वदन्ति तत् अङ्गीकरणीयम्। तदङ्गीकरोति चेदेव। अतः भगवान् भाष्यकारस्य एतद् वैशिष्ट्यमस्ति। भगवान् भाष्यकारः भगवान् सर्वत्र एकवारमपि एवं कुत्रापि न वदति मम अभिमतम् एतत्, अयं मम अभिप्रायः इति। कुत्रापि भाष्ये एकः अपि शब्दः भगवतः न लभ्यते अयं मम अभिप्रायः। अन्ये विद्वांसः ममाभिप्रायेण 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 इति वदन्ति, परन्तु भगवान् भाष्यकार न, इति वेदानाम् अभिप्रायः, इति वेदानाम् अभिप्रायः। सर्वत्र यत्र कुत्रापि यत् प्रतिपादयति, यदि तार्किकानां कुत्र तर्कः योग्यः अस्ति तत् अंगीक्रियते, कुत्र अयोग्यः अस्ति तत् तस्य खण्डनं क्रियते। यदा खण्डनं क्रियते तस्य तात्पर्यं किम्? वेदान् न अनुसरन्ति एते तर्काः। वेदानुगतं वेदानुसारं वेदमतं यदस्ति तद् यदि प्रतिपादने सहायकाः तर्काः योग्याः सन्ति, तत् विरोधिनः ये तर्काः सन्ति ते अयोग्याः, यतोहि वेदाभिप्रायम् अवगन्तुं न शक्नुवन्ति, तस्मात् विपरीतं नयन्ति। अतः वेदेषु यदुक्तं तदेव प्रमाणं, तदधिकृत्येव सर्वत्र तस्य तत्र तथा अर्थं सम्यक्तया बोधयति भगवान् भाष्यकारः। अत्र एवं कथनस्य तात्पर्यम् इति। अतः भगवान् भाष्यकारः अत्र तद् तमेव भावमत्र पुनः प्रतिपादयति। वेदेन उपदिष्टम् आत्मैकत्व दर्शनं शान्तदर्पैः अस्माभिः सर्वैः आदरणीयम् इति श्रीमत्परमहंस परिव्राजकाचार्य गोविंद भगवत पूज्यपाद शिष्य श्रीमदाचार्य श्री शंकर भगवतः कृतौ काठकोपनिषद भाष्ये द्वितीयाध्याये प्रथम भाष्यं समाप्तम्।
ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। हरि ओम श्री गुरुभ्यो नमः। हरि ओम। धन्यवाद स्वामी। ओम।